शंवर्णः तन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि युधं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः ईशान्याख्यास्यामः वर्णस्वरः मात्रावधं सामसन्धानः इत्युक्तशीर्षाध्यायः सहनौ यशः सहनौ ब्रह्मवत्ससं अदादत्संहिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्यौतिषमधिविद्यमधिप्रजमध्यात्मं सामघातसंहिता इत्यादक्षते अगादिलोकं पृथिवीपूर्वरूपं द्यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्तानम् इत्यदिलोकम् अदादिज्यौतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्तानम् अथादिविद्यम् आचार्यपूर्वरूपम् अन्ते वाद्युत्तररूपम् विद्यासन्धिः प्रवचनकं सन्तानम् इत्यदिविद्यम् अथादिप्रजम् मातापूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननकं सन्तानम् इत्यदिप्रजम् अथाध्यात्मम् अतराहणुपूर्वरूपम् उत्तराहणुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति मामघातसंहिताः य एवमेतामघातसंहिता व्याख्याता वेदाः सन्दीयते प्रजया वसुभिः ब्रह्मवक्षसेन अन्नाढ्येन सुवर्गेण लोकेन यत्सन्दसां ऋषभो छन्दोऽभ्योऽमृताः सम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवदारणो भूयासं शरीरं मे विसर्शनं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरि ब्रह्मणकोशोऽसि मेधया विहितः ऋतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणासीरमात्मनः वासागुंसि मम कावस्य अन्नपाने सुदर्भरा ततो मे श्रियमावहन् लोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोदरे सानि स्वाहा श्रेयान् वत्ससोऽसानि स्वाहा तन्भावः प्रविशानि स्वाहा समावः प्रविश स्वाहा तस्मिन् सहस्रसाजे निपकाभं द्वयुर्ये स्वाहा यदा प्रपथायन्ति यथा मासा अखज्जरम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा प्रतिवेशोषि प्रमागाहि वद्यस्वा भूर्भुवस्सु हरिति वा एतास्तिस्रो हृदयः तासामुखस्मैतां चतुष्टिं महासमस्य प्रमेदयते महैरे तद्ब्रह्म स आत्मा अन्या देवताः भूरिति वा अयं लोकः भुवैद्यन्तरिक्षं सुवरिभ्यसो लोकः महैद्यादित्यः आदित्येन वा वसन्ते महीयन्ते भुव इति वायुः सुव
सुवरित्यादित्ये महैति चन्द्रमाः चन्द्रमसावाव सर्वाणि ज्योतिगुंसि महीयन्ते मूर्ति वै भुवायिति सामानि सुवरिति यजोगुंसि महैति ब्रह्मा ब्रह्मणा वाव सर्वे महीयन्ते ऊरिति वै प्राणः भुवायित्यभानः सुवरिति व्यानः महैत्यन्नो अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतश्चतुर्थाः चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्म सर्वेऽस्मै देव वहन्ति स एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके यैषस्तन इवा वलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो यवोह्यशीर्षकबाले ऊरित्यग्नौ प्रतिष्ठति भुवैति वायौ सुवरित्यादित्ये महैति ब्रह्मणि आप्नोति स्वराज्यं नाप्नोति वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मा प्राणारामं मनः आनन्दं शान्ति समृद्धममृतो इति प्राचीन योग्योपास्व पृथिव्यन्तरिक्षं द्यौदिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाशात्मा इत्यदिभूतम् अदाध्यात्मं प्राणो ज्ञानो भान उदानश्रमानः चक्षुश्रोत्रं मनोवाक्पक् तत्सर्वमागुं जग्स्नावास्ति मध्या एतदधि विषाय ऋषिरवोचत् पान्तं वा इदं सर्वं पान्तेनैव पान्तर्गस्पृणोतीति ओमिति ब्रह्म ओमितीदं सर्वम् ओमित्येतदर्वृहत्मवा श्रावयेत्याश्रावयन्ते ओमिति सामानि गायन्ते ओगुं सोमिति शस्त्राणि अगुंसन्ति ओमित्यद्वर्युर्प्रतिगणं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नाः ब्रह्मोपाप्नवानीति ब्रह्मयोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयस्य स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजास स्वाध्याय प्रवचने च प्रजनिस्य स्वाध्याय प्रवचने च प्रजादिस्य स्वाध्याय प्रवचने च सत्यमिति सत्यवसारातीतरः अवैधि नभो नित्यवो ऋषिष्टिः स्वाध्याय प्रवचने ये वेति नाको मौद्गल्यः तद्दितवः अहं वृक्षस्थिरेरिव इत्यभिष्टं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमदमस्मि द्रविणकुंसवत्सतं सुमेधा अमृतोषितः इति संहारवेदानुवचनं वेदमनुसाचार्यो देवासिनमनुसास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रवदः आचार्याय प्रियन्दनमासित्य प्रजागन्तुं माभ्यहस्तेऽस्ति सत्यान्न प्रमतिलभ्यं धर्मान्न प्रमतिलभ्यं कुशलान्न प्रमतिलभ्यं भोग्येन प्रमतिलभ्यं स्वाध्याय प्रवचनाभ्यान्न प्रमतिलभ्यं देववृतकार्याभ्यान्न प्रमतिलभ्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवत्यानि कर्माणि तानि सेवितव्यानि योगितराणि यान्यस्माकं सुतरिधर्मणाः तेषां व्यासनेन प्रस्वदितव्यम्
श्रद्धया देयम् अश्रद्धया देयम् प्रिया देयम् प्रिया देयम् प्रिया देयम् संविदा देयम् अतयैदिरेकर्मविधिकित्सा वा वृत्तविधिकित्सा भास्यात् एतत्र ब्राह्मणाः सम्मर्शिनः युक्ता आयुक्ताः अलुप्ता ब्राह्मणाः सम्मर्शिनः युक्ता आयुक्ताः अलुप्ता धर्मकामायु तदा देवेषु वर्तेरन् तदा देषु वर्तेराः एषः आदेशः एषः उपदेशः एषः वेदो उपनिषत् एतदनुशासनम् एवम् उपासितव्यम् एव विष्णुगुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं श्रुतमवादिशं सत्यमवादिशं तन्मामावीत् तद्भक्तारमाण